राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीरङ्गमङ्गलमणिं करुणानिवासं श्रीवेङ्कटाद्रिशिखरालय कालमेघं श्रीहस्तिशैलशिखरोज्ज्वलपारिजातं श्रीशन्नमामि शिरसा यदुशैलदीपम्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्यसाधक स्वामिन् असाध्यं तव किं वद रामदूतदया सिन्धो मत्कार्यं साधय प्रभो। घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानङ्कुलशेखरम्। राम राम राम. Welcome to all of you. Swagatam. For this is the 10th class of our Learn to Chant Mukundamala Parayana Abhyasaha. This is the 10th class. In the last class, we did the revision of shloka number from 11 to 20. Now we will learn the shloka from 21 onwards. So this is almost kind of, we are in the halfway of our Mukundamala Parayana Abhyasaha, because there are totally about 40 shlokas, 20 shlokas we have done. So we'll start from the 21st shloka. Welcome to all of you once again. So what we'll do is, as usual, we will chant the first 20 shlokas. The panelists will chant the first 20 shlokas, and then we will start learning from the shloka 21. Swati. श्रीवल्लभेति श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापिनं प्रतिपदं कुरु मां मुकुन्द। विहान. जयतु जयतु देवो देवकी नन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंश प्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गः जयतु जयतु पृथ्वीभारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्।
नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं रम्या रामां मृदुतनुलतानन्दनेनापिरन्तुं भावे भावे हृदय भवने भावयेयं भवन्तम् नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासः नरके वा नरकान्तकप्रकामम् अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्ण त्वदीयपदपङ्कजपञ्जरान्तः अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम् करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीजिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जोजलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसि जनयने सशङ्खचक्रे मुरभिधिमाविरमस्वचित्तरन्तुं सुखतरमपरन्न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभीर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरैयातनाः नामीनः प्रभवन्ति पापरिपवः स्वामीननुः श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किन्न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाढं दुस्तरन् निस्तरेयम् कथमहमिति चेतो मास्मगाः कातरत्वम् सरसिजदृशि देवे तावकी भक्तिरेका नरकभीतिनिषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्धूतमोहार्मिमाले Once again, Trishnato ye
तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले दारावर्ते तनयसहजग्राहसङ्घाकुले च संसाराख्ये महति जलधौ मज्जतान्नस्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धन्तव चरितमपास्यान्यदाख्यानजातम् मास्मार्षं माधवत्वामपि भुवनपते चेतसापह्नुवानान् मा भूवन् त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणिद्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णल्लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयं जिघ्रघ्राणमुकुन्द पादतुलसीमूर्धन्नमाधोक्षजम् हे लोकाः शृणुत प्रसूतिमरणव्याधेश्चिकित्सामिमाम् योगज्ञाः समुदाहरन्ति मुनयो याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुत वो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रं प्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मन्नभः क्षुद्रारुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिनानतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलच्छायनामृता स्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम्. So we'll start from the 21st shloka. Vihan, continue. He Gopalaka. He Gopalaka. He Gopalaka. He Kripa Jalanidhe. He Kripa Jalanidhe. He Kripa Jalanidhe. He Sindhu Kanyapate. He
सिन्धुकन्यापते हे सिन्धुकन्यापते हे कंसान्तक हे कंसान्तक हे कंसान्तक हे गजेन्द्र करुणापारीण हे गजेन्द्र करुणापारीण हे गजेन्द्र करुणापारीण हे माधव हे माधव हे माधव हे रामानुज हे रामानुज हे रामानुज हे जगत्त्रय गुरो हे जगत्त्रय गुरो हे जगत्त्रय गुरो हे पुण्डरीकाक्ष मां हे पुण्डरीकाक्ष मां हे पुण्डरीकाक्ष मां हे गोपीजननाथ हे गोपीजननाथ हे गोपीजननाथ पालय परं पालय परं पालय परं जानामि न त्वां विना जानामि न त्वां विना जानामि तत्त्वां विना जानामि न त्वां विना जानामि न त्वां विना जानामि न त्वां विना comparatively easier shloka to chant. He Gopalaka, he Kripa Jalanidhe. Dha is Mahaprana. Kr. It is not kru. Kr. Kripa Jalanidhe. The dirgha again go. He always is dirgha. He Gopalaka, he Kripa Jalanidhe. He Sindhu Kanyapate. Dha Mahaprana. Sindhu Kanyapate. हे कंसान्तक हे कंसान्तक हे गजेन्द्र करुणापारीण Ndra, it is na the ra, 3 letters are there. Gajendra Karuna, na dirgha there. Pa again dirgha, ri dirgha, na. Karuna Parina, that's how it needs to be pronounced. Karuna Parina. He Madhava, Madhirga and Dha is Mahaprana. Madhava. He Ramanuja, Ramanuja. He Jagatraya Guru. There are 2 tas there and 1 rakara there. Jagatraya Guru. It is not Jagatraya Guru. Jagatraya Guru. Jagatraya Guru. He Pundarikakshamam. Ksha it is Pundarikakshamam. He Gopi Jananath. Pad is there. Dirgha there. P Gopi Jananath. Tha Mahaprana. Palaya Param Janami Paranjanami Na Tvam Vina. Na Tvam Vina. That's how it is pronounced. हे गोपालक हे कृपा जलनिधे हे सिंधु कन्यापते हे गोपालक हे कृपा जलनिधे हे गोपालक हे कृपा जलनिधे हे गोपालक हे कृपा जलनिधे हे सिंधु कन्यापते हे गोपालक हे कृपा जलनिधे हे सिंधु कन्यापते हे गोपालक हे कृपा जलनिधे हे सिंधु कन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव
हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपी जननाथ पालय परं जानामि तत्त्वां विना न त्वां विना न त्वां विना हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपी जननाथ पालय परं जानामि न त्वां विना हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपी जननाथ पालय परं जानामि न त्वां विना हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपी जननाथ पालय परं जानामि न त्वां विना हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते
हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष मां हे गोपी जननाथ पालय परं जानामि न त्वां विना. धन्यवादः. One other common mistake that I've heard people telling while this shloka is, we start with He Gopalaka, He Kripa Jalanidhe, He Sindhu Kanyapate. When it comes to the second line, it becomes E Kamsantaka, E Gajendra Karuna Parina. He becomes Ye. It is not right. So please do not make that mistake. Always her needs to be pronounced very clearly. He Kamsantaka, He Gajendra Karuna Parina, He Madhava. That's how it needs to be pronounced. Her needs to be very clearly pronounced. Swati, same shloka twice. He Gopalaka. हे गोपालक हे कृपा जलनिधे हे सिंधु कन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष मां हे गोपी जननाथ पालय परं जानामि न त्वां विना. हे गोपालक हे कृपा जलनिधे हे सिंधु कन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष मां हे गोपी जननाथ पालय परं जानामि न त्वां विना. Dhanyavadah. Since there were requests, I am trying to split the shloka wherever it is in the line, wherever it is possible. I'm trying to split and teach so that it is easy for you to chant. Bhaktapaya bhujangagarudamanih. Bhaktapaya bhujangagarudamanih. Bhaktapaya bhujangagarudamanih. Trailokya rakshamanihi. Trailokya rakshamanihi. Trailokya rakshamanihi. Gopi lochana chatakambudamanihi. Gopi lochana chatakambudamanihi. Gopi lochana chatakambudamanihi. Saundarya mudramanihi. Saundarya mudramanihi. Saundarya mudramanihi. Yah kantamani rukmini ghanakuchadvandvaika bhushamanihi. Yah kantamani rukmini ghanakuchadvandvaika bhushamanihi. Yah kantamani rukmini ghanakuchadvandvaika bhushamanihi. Shreyo devashikha manirdishatu no gopala chudamanihi. Shreyo devashikha manirdishatu no gopala chudamanihi. Shreyo devashikha manirdishatu no gopala chudamanihi. For people who attended the first class, when Mahabhaga was introducing the Mukundamala, he told about 3 shlokas. He was referring to these 3 shlokas: Mani shloka, then next 3 shloka, which is Mani, Mantra, and Aushadha. These are
three shlokas are considered as like the very important or the jewels of Mukundamala. Please practice it nicely. So in this shloka, Manihi keeps repeating everywhere. Bhakta Paya Bhujanga. Bha is Mahaprana. Bhakta Paya Bhujanga. Bhujanga. Khakaganga and Ga. Bhujanga. Garuda Manihi. Manihi. Trailokya Raksha Manihi. Trai ta ra yai. Trailokya. Ka ya. Both needs to be heard very clearly, and it is ka, not ga. Trailokya Raksha Manihi. When we join and say it becomes Bhaktapaya Bhujanga Garuda Manis Trailokya Raksha Manihi. Sa comes if we join together and say. If we split, it becomes Manihi Trailokya Raksha Manihi. We should not be saying Manihi Strailokya. We should not be saying Manihi Trailokya Raksha Manihi. In the second line, Gopi Lochana, P dirgha there, Lochana Chata Kambuda Manihi. It is cha and not ja. This is a common mistake where I've heard many people making that mistake. It is cha. Gopi Lochana. It is not Jata Kambuda. It is Chata Kambuda. Gopi Lochana Chata Kambuda Manihi. Ma ba ukara. Mbu Kambuda. Gopi Lochana Chata Kambuda Manihi. Saundarya Mudra Manihi. Na the Saundarya ya and Rakara. Mudra Dra Manihi. Saundarya Mudra Manihi. Yaha Kanta Mani Rukmini. Again it is ka, not ga. Not Rukmini. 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 It is not Rukmani. Rukmini. Na dirgha. Rukmini. Gha Mahaprana. Ghana Kucha. Dvandvaika. Dva. It is Dva. Again Nakara. Dvai. Dvandvaika. Bhusha Manihi. Bha Mahaprana. Bhusha Manihi. Yah Kanta Mani Rukmini Ghanakucha Dvandvaika Bhusha Manihi. It is single word, so we have to be telling all together. Shreyo Deva Shikha Kha Mahaprana. Deva Shikha Manihi. If you want to split that. Deva Shikha Manir Dishatu. Rakara there. Deva Shikha Manir Dishatu no Gopala Chuda Manihi. Chu there is dirgha there. Chuda Manihi. That's how it needs to be pronounced. Bhaktapaya Bhujanga Garuda Manihi. Trailokya Raksha Manihi. Bhaktapaya Bhujanga Garuda Manihi. Trailokya Raksha Manihi. Bhaktapaya Bhujanga Garuda Manihi. Trailokya Raksha Manihi. Gopi Lochana Chata Kambuda Manihi. Saundarya Mudra Manihi. Gopi Lochana Chata Kambuda Manihi. Saundarya Mudra Manihi. Gopi Lochana Chata Kambuda Manihi. Saundarya Mudra Manihi. Yah Kanta Mani Rukmini Ghanakucha Dvandvaika Bhusha Manihi. Yah Kanta Mani Rukmini Ghanakucha Dvandvaika Bhusha Manihi. Yah Kanta Mani Rukmini Ghanakucha Dvandvaika Bhusha Manihi. Shreyo Deva Shikha Manirdishatu no Gopala Chuda Manihi. Shreyo Deva Shikha Manirdishatu no Gopala Chuda Manihi. Shreyo Deva Shikha Manirdishatu no Gopala Chuda Manihi. Bhaktapaya Bhujanga Garuda Manihi. Trailokya Raksha Manihi.
गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः भक्तापाय भुजङ्गगारुडमणिः त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः भक्तापाय भुजङ्गगारुडमणिः त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः. Now I will teach the full line together. So now maybe there will be one or two changes. So you have to observe that. So for people who are telling the full line, you can practice this way. Bhaktāpāya bhujangagarudamanisttrailokya rakṣāmanihi गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः. धन्यवादः. स्वाति कंटिन्यू. शत्रुच्छेदैकमन्त्रम् शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रम् संसारोत्तारमन्त्रम् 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 समुपचिततमः सङ्घनिर्याणमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् समुपचिततमः
सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् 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 व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् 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 जिह्वे श्रीकृष्णमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जप जप सततम् जप जप सततम् जन्म साफल्यमन्त्रम् जन्म साफल्यमन्त्रम् जन्म साफल्यमन्त्रम् very important shloka, very powerful shloka. Shatruchhedaika mantram, cha mahaprana. Shatruchhedaika mantram, Shatruchhedaika mantram. Mantram to be pronounced very clearly. Ma, n, ta, ra and anuswara. Mantram. We should be very clear in all the places. Shatruchhedaika mantram. Sakala mupanishad vakya. Upanishad vakya dva it is Upanishad vakya kya vakya sampujya mantram ma pa pu dirgha there sampujya j ya sampujya mantram. The reason why we also go letter by letter is it is easy for you when you are chanting, so that you can read each letter by letter, identify each letter and read each letter. That's how we will do the perfect parayanam, the reading. That's how we will improve our reading. Sakala Mupanishad Vakya Sampujya Mantram. Samsarottara Mantram. Again, here it is, there are two tas. It is not Samsarottara Mantram, it is ta. Samsarottara mantram samupachita tamasangha. Samupachita, there are two tas there. Samupachita tamasangha, there are two sas there. Tamasangha, it is not tamasangha, tamasangha gha mahaprana. Sangha niryana mantram, rya ya dirgha and rakara. Niryana mantram, sangha niryana mantram. Samupachita tamasangha niryana mantram. Next third line. Sarvaishwaryaika mantram. Sarvai va I and rakara, all the three. Sarvaishwarya sha it is sha. Sarvaishwaryaika mantram. Vyasana bhujaga sandashta sha there. Na da sandashta santrana natara, like mantra santrana. Santrana mantram. Vyasana bhujaga sandashta santrana mantram. Jihve Shri Krishna mantram. Japa japa satatam. Janma nama janma sapalya. It is not fa, it is pa. Janma sapalya. Lya lya sapalya mantram. That's how it needs to be pronounced. Shatruchhedaika mantram sakala mupanishadvakya sampujya mantram. Shatruchhedaika mantram sakalam upanishadvakya sampujya mantram. Shatruchhedaika mantram sakalam upanishadvakya sampujya mantram. Samsarottara mantram
समुपचिततमः सङ्घनिर्याणमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम् शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम्. Now I'll tell the full line together. In the first two lines, there will be no much difference. In the third and fourth line, there will be slightly some difference. You can note that. Shatruchedaikamantram sakalamupanishadvakyasambhujyamantram samsarottaramantram samupachitatamas sanghaniryanamantram सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रम् शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम्
शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रम् संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम्। उत्तमं, धन्यवादः। कंटिन्यू। व्यामोहप्रशमौषधम् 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 मुनिमनोवृत्तिप्रवृत्त्यौषधम् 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 दैत्येन्द्रार्तिकरौषधम् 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 त्रिभुवने सञ्जीवनैकौषधम् त्रिभुवने सञ्जीवनैकौषधम् त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् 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 भवभयप्रध्वंसनैकौषधम् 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 श्रेयः प्राप्तिकरौषधम् श्रेयः प्राप्तिकरौषधम् श्रेयः प्राप्तिकरौषधम् पिबमनः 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 श्रीकृष्णदिव्यौषधम् श्रीकृष्णदिव्यौषधम् श्रीकृष्णदिव्यौषधम्. This is the Aushadha shloka. We saw the mani, we saw the mantra shloka, and this is the Aushadha shloka. Vyamoha, vya, it is va, ya, vyamoha, prashamaushadham, dha mahaprana. Aushadham, everywhere it is dha is mahaprana. Vyamoha prashamaushadham muni mano vritti. Vritti, again two tas there. Vritti pravrityaushadham, again pravri, two tas, pravrityaushadham. Yav, t, two tas and ya, all three letters should be heard very clearly. Pravrityaushadham. That's how it needs to be pronounced. Second line, Daityendrarti. Daityen and Ndara, Daityendrarti, ra there and ti alpa prana. Daityendrarti karaushadham tribhuvane, tribhuvane sanjeevanaikaushadham, ji dirgha there, sanjeevanaikaushadham. Third line, bhaktatyanta hitaushadham. Kta, both should be heard very clearly. Bhaktatyanta, tya, again, tyanta, atyanta, bhaktatyanta hitaushadham. Bhava bhaya, both bhas are mahaprana. Bhava bhaya pradhvamsa naikaushadham. Dha mahaprana. Pradhvam, dha is mahaprana. Pradhvamsa naikaushadham. Bhava bhaya pradhvamsa naikaushadham. That's how it is pronounced. In the last line, Shreyaha prapti.
Shreyah Prapti Karaushadham. Ya followed by Visarga and followed by pra. Therefore, it becomes Shreyah Prapti. Shreyah Prapti Karaushadham Piba Manaha Shri Krishna Divyaushadham. Okay, so note all the letters and pronouns. Chant the shloka without any mistakes. Vyamoha prashamaushadham munimano vritti pravrutyaushadham. Vyamoha prashamaushadham munimano vritti pravrityaushadham. Vyamoha prashamaushadham munimano vritti pravrityaushadham. Daityendrartikaraushadham tribhuvane sanjeevanaikaushadham. Daityendrartikaraushadham tribhuvane sanjeevanaikaushadham. Daityendrartikaraushadham tribhuvane sanjeevanaikaushadham. Bhaktaatyantahitaushadham bhavabhayapradhvamsanaikaushadham. Bhaktaatyantahitaushadham bhavabhayapradhvamsanaikaushadham. Bhaktaatyantahitaushadham bhavabhayapradhvamsanaikaushadham. Shreyah praptikaraushadham piba manaha Shri Krishna Divyaushadham. Shreyah praptikaraushadham piba manaha Shri Krishna Divyaushadham. Shreyah praptikaraushadham piba manaha Shri Krishna Divyaushadham. Vyamoha prashamaushadham munimano vritti pravrityaushadham. Daityendrartikaraushadham tribhuvane sanjeevanaikaushadham. Vyamoha prashamaushadham munimano vritti pravrityaushadham. Daityendrartikaraushadham tribhuvane sanjeevanaikaushadham. Vyamoha prashamaushadham munimano vritti pravrityaushadham. Daityendrartikaraushadham tribhuvane sanjeevanaikaushadham. Bhaktaatyantahitaushadham bhavabhayapradhvamsanaikaushadham. Shreyah praptikaraushadham piba manaha Shri Krishna Divyaushadham. Bhaktaatyantahitaushadham bhavabhayapradhvamsanaikaushadham. Shreyah praptikaraushadham piba manaha Shri Krishna Divyaushadham. Bhaktaatyantahitaushadham bhavabhayapradhvamsanaikaushadham. Shreyah praptikaraushadham piba manaha Shri Krishna Divyaushadham. Vyamoha prashamaushadham munimano vritti pravrityaushadham.
दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम्. Dhanyawadaha. We'll see all the 4 shlokas that we learned today. I know we are late, maybe 1 more minute and then we can do it. Hey Gopal, I'll take it in little higher pitch. Hey Gopalaka, hey Kripa Jalanidhe, hey Sindhu Kanyapate, हे कंसांतक हे गजेंद्र करुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुंडरीकाक्ष मां हे गोपी जननाथ पालय परं जानामि न त्वां विना तापाय भुजंगगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रं संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम्. Next week we'll do the practice of this.
Thank you for all for joining. Sarve bhavantu sukhinah, sarve santu niramayah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet, kale varshatu parjanyah, prithvi sasya shalini, deshoyam kshobarahitah, brahmana samtu nirbhayah, swasti prajabhyah paripalayamtam, nyayena margena mahim mahishah. गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु धन्यवादः राम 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 will all will meet in our next Friday class राम राम राम